व्यक्तित्व परिचय पंडित दीनदयाल उपाध्याय षोडशत्यधिक नवदशशततमे वर्षे सेप्टेम्बर पंचविंशति दिनांके राजस्थान प्रदेशस्य जयपुर नगरस्य समीपे एकस्मिन् ग्रामे जातः अयम् लेखकः समाजसेवकः तथा च संघप्रचारकः आसीत्। तस्य पिता रेलस्थानके स्टेशन मास्टर रूपेण कार्यरतः आसीत्। तस्य माता धार्मिक विचारिणी आसीत्। यदा सः बालः आसीत् तदैव तस्य पिता दिवंगतः जातः। किञ्चित् समयानन्तरं तस्य माता अपि दिवंगता जाता। सः अध्ययने बहु कुशाग्र बुद्धिशीलः आसीत्। दशमकक्षायां सः संपूर्ण राजस्थाने प्रथमस्थानं प्राप्तवान्। कालांतरे सः प्रशासकीय परीक्षायां उत्तीर्णः जातः। किन्तु सः आंग्ल सर्वकारस्य अधीनतायां कार्यं न कृतवान्। सप्तत्रिंशत्यधिक नवदशशततमे वर्षे यदा सः कानपुर नगरे स्नातक परीक्षां ददाति स्म तदा तस्य सहपाठी बालूजी महाशब्दे महोदयस्य प्रेरणायाः सः संघस्य संपर्के आगतः। तदा हेगडेवार महोदयः अपि कानपुरनगरे एव आसीत्। अतः तस्य सानिध्ये सः संघस्य प्रशिक्षणं प्राप्तवान्। संघमाध्यमेन एव सः राजनीतिक्षेत्रं प्रति आगतवान्। एकपञ्चाशत्यधिक नवदशशततमे वर्षे जनसंघस्य स्थापना जाता। डॉक्टर श्यामप्रसाद मुखर्जी तदा तस्य अध्यक्षः आसीत्। तथा च दीनदयाल महोदयः महामंत्री नियुक्तः जातः। सप्तषष्टिः अधिक नवदशशततमवर्षपर्यन्तं सः महामंत्री आसीत्। अनन्तरं सः अध्यक्षः नियुक्तः जातः। किन्तु सः केवलं त्रिचत्वारिंशत् दिवसपर्यन्तम् एव अध्यक्षः आसीत्। यतः फरवरी अष्टषष्टिः अधिक नवदशशततमे वर्षे मुगलसराय नामके रेलस्थानके तस्य हत्या अभवत्। सः अस्माकं कृते आदर्शः अस्ति। अद्यापि सम्पूर्णदेशे तस्य नाम्ना शिक्षा संस्थानानि मार्गाः प्रतिमाः सन्ति। ते तस्य स्मरणं कारयन्ति। धन्यवादः।